अथ 12 हे श्री कृष्ण जी, हमें श्रीमद् भगवद गीता पढ़ने, सुनने और समझने की शक्ति दीजिए। संजय उवाच तं तथा कृपयाविष्टं श्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदन। श्रीभगवानुवाच कृतस्त्वाकशमलमिदं जिष्णुसमुपस्थितम् अनार्यायजुष्टं स्वर्गयं कीर्तिकरमर्जुन। कलेभ्यमात्मगमः पार्थनेत्युपपद्यते यन्त्रं विद्युदौर्बल्यं यस्य प्रबोधिस्य परन्तप। कथं भीष्महं संख्ये द्रोण च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हार्वरिसूदन। गुरुन् हत्वा हि महानुभावात् श्रेयो भोक्तुं वेश्यमपि लोके हत्वार्थकामांस्तु गुरुनिहेव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चेदन्यकत्रन्नो गर्यो यद्धा जयेम यदि वा नो जयेयुः। यानेन हत्वा न जिजीविषामस्ते अवस्थिता प्रमुखे धातराष्ट्रा। कार्पण्यदोषोपहत्स्वभावः पृच्छामि त्वं धर्मसम्मूढचेता। यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यतेऽहं शाधिं मां त्वां प्रपन्नम्। न हि प्रपश्यामि मपापनुज्ञात् शोकमुक्षोषमिन्द्रियाणाम् अवाप्य भूमा वत्सवन्नं मृदं राज्यं सुरनामापि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योतस्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयो मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यान्वशोचस्त्वं प्रज्ञावादांश भाससे गतासून् गतासूषं नानुशोचन्ति पंडिताः। न त्वयाहं जातु नासं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे व्यमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्त्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगामापायिनो अनित्यास्तां स्थितिक्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभः समदुःखसुखं धीरं सोऽमृतव्याय कल्पते। नास्तो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वयोस्तत्त्वदर्शिभिः। अविनाशी तु तद्विधि येन सर्वमिदं ततं विनाशं व्यवसाय न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो अप्रमेयस्य तस्मादुद्यस्व भारत। य एनैम वेत्ति हन्तारं यस्वेन मन्यते हतम् उभोतो न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन्नाय भूत्वा भविति वा न भूय
अजो नित्यः शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एनमज्जव्ययं कथं स पुरुष पार्थ कं घात्यति हन्ति कम् वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शास्त्राणि नैनं दहति पावकः न चैनं क्लेद्यन्त्यापो न शोष्यति मारुतः अच्छेद्यो य मध्याह्यो अयम् अक्लेद्यो अशोष्य एव च नित्यः सर्वगतः साणुर्चलो अयं सनातनः अव्यक्तो अयं चिन्त्यो अयं विकार्यो अयमुच्यते तस्मादेवं विदित्वेनं नानुशोचर्तुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युध्रुवं जन्म मृत्युस्य च तस्मादपर्यायार्थे न त्वं शोचितुमर्हसि अव्यक्तादानि भूतानि व्यक्तं ध्यानि भारत अव्यक्तनिधनान्येतत्र का परिदेवना आश्चर्यवत् पश्यति कशिदेनमाश्चर्यवद्यति तथैव चान्यः आश्चर्यवच्चेन्मन्यः शृणोति श्रुत्वाप्येन वेद न चैव कश्चित् देहि नित्यं वध्योऽयं देहे सर्वस्य भारत तस्मात् सवर्णीभूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष्य न विकम्मति महर्षि धर्मयादियुद्धात् श्रेयो अन्यत्र न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्मयं सङ्ग्रामं न करिष्यसि ततः स्वधर्मकीर्तिं च हित्वा पापं वाप्स्यसि अकीर्ति चापि भूतानि कतिशन्ति ते अव्ययां सम्भावितस्य चाकीर्ति मरणादतिरिच्यते भयाद्रणादुपरतं मंसयन्ते त्वां महारथा येषां च त्वं बहुमतो आवाच्यवादांश्च बहून् विदिशन्ति त्वाहिता निन्दत्वत्सामर्थ्य ततो दुःखतरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा मा भोक्ष्यसे महीम् तस्मादुदित्य कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृता लाभलाभो जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते अभिहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तो यया पार्थकर्मबन्धप्रहस्यसि नेहाभिक्रमाशनोऽस्ति प्रत्यवायो न विद्यते स्वल्पमस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुरु नन्दन बहुशाखाहन्तानाश्च बुद्धयो अव्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्यविपक्षितः वेदवारतः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोग्येश गतिं प्रति भोगेश्वर्यप्रसक्तानां तयापहत चेतसां व्यावसायिकमा बुद्धि समादो न विधीयते
त्रैगुण्य विषया वेदा निस्त्रिगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनर्थ उद्पाने सर्वतः सम्प्लुदोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाविकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गत्यक्त्वा धनञ्जय सिद्धय सिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेण हवरं कर्म बुद्धियोगानञ्जय बुद्धो शरणं वनविच्छ कृपणाफलहेतव बुद्धियुक्तो जहातीह उभे सकृद दुष्कृते तस्माद्यो यायुज्वस्य योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धन विनिमुक्ता पदं गच्छन्तनामयम् यदा ते मोहकलीलं बुद्धिव्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोत्रव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधवाचला बुद्धिस्तदा योगं वाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितिदति किं प्रभाषेत किमासीत् व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामन् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मनः तुष्टः स्थितप्रज्ञस्य दोच्यते दुःखेष्वनि उद्विग्नं न सुखेषु विगतस्पृह वीतरागभयक्रोधः स्थितधीम्नुच्यते यः सर्वत्रानभिस्त्रेहश्च प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मो अङ्गनाविसर्वश इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिर्वर्तन्ते निराहारस्य देहिना रसवर्जं रसोऽपस्य परं दृष्टा निर्वर्तते यततोऽपि कौन्तेय पुरुषस्य विपक्षितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते संगात संजायाते कामः कामक्रोधोऽभिजायते क्रोधाद्वति सम्मोह सम्मोहता स्मृति विभ्रम स्मृतिभ्रंशाद् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेस्तु विषयान्द्रियेष्वेश्वरन् आत्मवश्ये विधीयेत्मा प्रसादं नधिगच्छति प्रसादे सर्वदुःखानां हानिस्योपजायते प्रसन्नचेतसो याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणा हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावामि वाम्बसि तस्मागस्य महाबाहो निगृहीतानि सर्वश इन्द्रियाणि अर्थेवस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागृति संयमी यस्या जाग्नति भूतानि सा निशा पश्यतो मुनेः
आपूर्यमाणमचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्यत तद्दुःखात्मां यं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वं तुमाक्षरति निःस्पृह निर्ममो निरहङ्कार स शान्तिम् अधिगच्छति एषा ब्राह्मी स्थितिः पार्थनैना प्राप्य विमुह्यति स्थित्वास्य मन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्याय संपूर्ण। बोलिए श्री कृष्ण भगवान की जय।